થાય છે એ આપણે જોઈશું. દદાતો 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 ઈશ્વરસ્ય નામના કિંચિત દદાતો દિનદ્વયમ વ્યતીતમ बहु बुभुक्षितः अस्मि कृपया किंचित भोजनाय ददातु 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 ईश्वरः भवतां कल्याणं करिष्यति भवतां रक्षां करिष्यति कृपया किंचित भोजनाय ददातु ददातु ददातु. हाँ तत्र एकं गृहं दृश्यते खलु तत्र गत्वा भिक्षा याचनां करिष्ये तत्र भिक्षां प्राप्स्ये निश्चयेन. ददातु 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 अस्ति गृहे कापि किंचित भोजनाय ददातु भो कापि अस्ति गृहे किंचित भोजनाय ददातु. ओ भिक्षुकः इत दूरगच्छन् किमपि नास्ति अन्यत्र गच्छ. भो मातः एवं मा वद किंचित भोजनाय ददातु दिनद्वयं व्यतीतं बहु बुभुक्षा अस्ति कृशः अपि अस्मि किंचित तु ददातु भो. एकवारं उक्तमया ज्ञानं न भवति वा किमपि नास्ति अन्यत्र गच्छ. अरे एवं मा वद किंचित ददातु ईश्वरः भवतां कल्याणं करिष्यति भो. कतिवारं वदामि किमपि नास्ति अन्यत्र गच्छ दूरं गच्छन. अस्तु यथा भवत्याः इच्छा अन्यत् किम् अन्यं गृहं गमिष्ये अन्यत्र भिक्षां याचिष्ये. ददातु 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 ददातु. कदाचित् मम गृहात् आगच्छति. ओ भिक्षु कुतः आगच्छति. अहं तस्मात् गृहात् आगच्छामि माता. तत्र कापि युवती आसीत् किम्. आम् एका वधू आसीत्. तया किमपि दत्तं भवते किमपि प्राप्तं भवता. अरे किमपि न दत्तं. अपमानं कृत्वा निष्कासितो अहं किमपि न दत्तम्. एवं वा सा मम वधूः अस्ति तस्याः एतावत् साहसं यत् तया भवान् रिक्तहस्तो निष्कासितः आगच्छतु मया सह अद्य तु सा गता इति जानातु. उत्तमम् आगच्छामि. अयि गीते कुत्र कृता शीघ्रम् अत्र आगच्छ. ओ गीते एषः भिक्षुकः अस्माकं गृहं भिक्षार्थम् आगतवान् किम्. आम् आगतवान्. तव्यातं किम् उक्तं. भोजनाय दातुं किमपि नास्ति अन्यत्र गच्छतु इति. ओहो तव्या मम अनुपस्थितौ साक्षात् एव उक्तं वा. तव एतावत् साहसं यत् मम अनुपस्थितौ स्वयं निर्णयं करोति. इतोपि अहं जीविता अस्मि. गृहव्यवहारस्य निर्णयं त्वं कथं कर्तुं शक्नोषि. क्षम्यतां मातः परमेवं न भविष्यति. इदानीं समीचीनम् एवमेव भवितव्यम्. ओ भिक्षुक अत्र आगच्छ. आं माता आगच्छामि. ध्यानेन शृणु. अहम् अस्य गृहस्य स्वामिनी. अस्य गृहस्य सर्वविधं निर्णयम् अहमेव करोमि. अतः अहं त्वां वदिष्ये किमपि नास्ति अन्यत्र गच्छतु. अरे एषा तु तस्याः अपि गुरु वर्तते सासु खलु किन्तु अहं पुष्पा नाम भिक्षुकः अन्यं गृहं गत्वा याचिष्ये. झुकेगा नहीं साला. खूबसूरत बहुत एकदम एक्सीलेंट.